नमस्ते प्रिय प्रेक्षकाः सम्प्रति वार्ताः श्रूयन्तां प्रवाचकः डॉक्टर मारार्जी। छत्तीसगढ़ राज्ये बिजापुर देशे माओवादीसङ्घः सुरक्षासेनाभिः सह सञ्जाते सङ्घर्षणे 3 रक्षिपुरुषाः मृताः। रक्षिसेनाश्च 15 माओवादी तीव्रवादिनः च निहताः आसन्। अङ्गभङ्गो इतर 2 रक्षिपुरुषो आदुरालयं प्रति प्रविष्टौ स्तः। बिजापुर दन्तेवाला मंडल सीमायां माओवादीसङ्घस्य सान्निध्यमदि इति रहस्यविवरणस्य पश्चात्तले एव तेषाम् अन्वेषणानां व्यावृतानां रक्षिपुरुषाणां लक्ष्यीकृत्य माओवादीसङ्घः नालिकाशस्त्राणि प्रयोज्य आक्रमणं चक्रुः। मृताः माओवादीसङ्घाः न प्रत्यभिज्ञाताः। प्रदेशात् अस्मात् आयुधाः गुशुण्डिसामग्र्यः च निगृहीताः सन्ति। छत्तीसगढ़ राज्ये अस्मिन् वर्षे सुरक्षासेनया सह सञ्जातसङ्घर्षणे 75,200 सेनासङ्घाः निहताः सन्ति। आङ्गीयसाङ्केतिक सर्वकलाशालायाः उपकुलपति नियमन विषये विलम्ब विषय हेतुना कुलपतिं विमर्श्य सर्वोच्च न्यायालयः उपकुलपति नियमने भूतपूर्व न्यायाधीशं सुधांशु धुलिया महोदयम् अध्यक्षरूपेण सर्वोच्च न्यायालयः न्ययोजयन् अस्ति। तथापि अस्मिन् विषये राज्यकुलपतिः श्री राजेन्द्र अर्लेकर विलम्बे वर्तते इति सर्वोच्च न्यायालयेन निर्णयं कृतमस्ति। केरल सर्वकारः कुलपतिश्च उपकुलपति निर्णय विषये भिन्नाभिप्राये सञ्जाते सति परिहारार्थमेव सर्वोच्च न्यायालयः न्यायाधीशं सुधांशु धुलिया महोदयं नियुक्तवान् अस्ति। आङ्गीय सर्वकलाशालायां कृते 5 नामानि, साङ्केतिक सर्वकलाशाला विषये निर्दिष्ट 4 नामानि एव अन्वेषणसमित्या अक्टोबर् मासस्य 14 दिनाङ्के मुख्यमन्त्रिणं समर्पणं कृतम् अस्ति। धन्यवादः।